इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः तमावर्तः इति आद्यं नाम सम् आङ् इति उपसर्गद्वयं वृत धातोः अच् प्रत्ययः तदा समावर्तः इति लभ्यते पदं सम्यक् आवर्तकः समावर्तः इति तत्र अर्थः अस्य संसारचक्रस्य यथापूर्वं प्राणिनां कर्मानुसारेण आवर्तनं करोति भगवान् इत्येवं चक्रप्रवर्तकत्वात् भगवान् समावर्तः इत्युच्यते। समावर्ताय नमः। निवृत्तात्मा निवृत्तः आत्मा यस्य सः निवृत्तात्मा निवृत्तस्वरूपः आत्मशब्दस्य स्वरूपम् इत्यर्थः। निवृत्तः आत्मा निवृत्तः इति एकः पाठः अनिवृत्तः इति च अपरः पाठः द्वेधापि योजयितुं शक्यते। सर्वेभ्यो विषयेभ्यो निवृत्तः इत्युक्ते सङ्गरहितः वृतधातुः वर्तते ततः कतप्रत्यये कृते निवृत्तः नञ् समासे कृते अनिवृत्तः इति द्वेधा भवति। असङ्गः इत्यर्थो विवक्षितश्चेत् निवृत्तात्मा इति प्रयोक्तव्यम् अथवा सर्वत्र लोक सृष्टिस्थिति परिपालनकार्येषु सर्वदा सर्वत्र वर्तमानत्वात् अनिवृत्तः इत्यपि भगवान् स्तोतुं शक्यते। द्वेधापि अर्थवर्णनं सम्भवति। एवञ्च निवृत्तात्मा अथवा अनिवृत्तात्मा निवृत्तात्मने नमः अनिवृत्तात्मने नमः इति चतुर्थ्यां भवति। दुर्जयः इति तदनन्तरं क्लेशेन जेतुं शक्यः दुःखेन जेतुं शक्यः दुर्जयः जीजये इति धातोः खल् प्रत्ययः जेतुं न शक्यते इति दुर्जयः। दुर्जयाय नमः। दुरतिक्रमः अत्रापि प्रायेण पूर्वोक्त एव अर्थः। दुर् अति इति उपसर्गद्वयपूर्वक क्रमधातोः खल् प्रत्ययः। सर्वोऽपि प्रपञ्चः भगवदाज्ञाम् अनुसृत्य वर्तते। भीषास्मात् वातः पवते भीषोदेति सूर्यः इत्यादि श्रुतिबलात् सर्वोऽपि प्रपञ्चः भगवदधीनः इत्यभिप्रायेण भगवान् दुरतिक्रमः इति दुःखेन अतिक्रमितुं योग्यः इति दुरतिक्रमः तम् अतीत्य गन्तुं न शक्यते इति प्रायेण दुर्जयः इत्यस्मिन् अर्थे एव इदमपि पदं प्रयोक्तव्यम्। दुरतिक्रमाय नमः। दुर्लभः इत्यग्रे दुर्लभया लभ्यः इति कृत्वा दुर्लभः दुर्लभया भक्त्या भगवान् प्राप्तुं शक्यते। भक्त्या लभ्यस्त्वनन्यया इति भगवद्वचनं वर्तते गीतावचनं। लभधातुः दुः इति उपसर्गः लभधातोः खल् प्रत्ययः दुर्लभः इति भवति। दुर्लभाय नमः। दुर्गमः इति तदनन्तरं दुःखेन गम्यते ज्ञायते इति दुर्गमः। क्लेशेन अवगन्तव्यः क्लेशेन अवगन्तव्यं स्वरूपं यस्य सः दुर्गमः इति। प्रत्यर्थकधातूनां ज्ञानार्थकत्वं च वर्तते इति प्रसिद्धं। प्रकृते गमधातुरस्ति। दुःखेन गम्यते ज्ञायते इत्यर्थे गमधातोः खल् प्रत्ययः दुर्गमाय नमः। दुर्गः इति तदनन्तरं तत्रापि दुर् इति उपसर्गः गमधातुः डप्रत्ययः दुर्गः इति। दुःखात् गच्छन्त्यस्मिन् इति अधिकरणार्थे अयं प्रत्ययः इति स्वीकुर्मः। प्रायेण अर्थस्तु तात्पर्यं पूर्वोक्तरीत्या एव वक्तुं शक्यं। दुर्गाय नमः। तदनन्तरं दुर्गो दुरावासः इति। दुरावासः समाधिसमये योगिभिः दुःखेन आवास्यते इति दुरावासः। दुःखेन स्वस्मिन् प्रतिष्ठाप्यते भगवान्। दुःखेन इत्युक्ते क्लेशेन इत्यर्थः। अनायासेन तु न किन्तु महता अभ्यासपाटवेन एव भगवान् प्राप्यते इति तु प्रसिद्धं। तदभिप्रायेण दुःखेन आवास्यते इति दुरावासः। आ इत्युपसर्गः वसधातुः खल् प्रत्ययः दुरावासः इति भवति।
दुरावासाय नमः। दुरारिः इति अन्तिमं नाम। ये दुरारिणः भवन्ति, दुर्मार्गगामिनः भवन्ति, दुष्टाः ये, तान् हन्ति इति दुरारिः इति। दुर् इति उपसर्गः, तृ गतौ इति धातुः, निनिप्रत्ययः। निनिप्रत्ययः तदानीं दुरारी इति शब्दः भवति। दुरारी, दुरारिणौ, दुरारिणः तान् हन्ति, अनुधातुः, अनुधातोः क्विप्रत्ययः, तदानीं दुरारिः इति शब्दो निष्पद्यते। दुरारिघ्ने नमः इति चतुर्थ्यां प्रयोक्तव्यम्।